श्री आदित्यहृदयम्। ततो युद्धपरिश्रातं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्या युद्धया समुपस्थितं। दैवतैश्च समागम्य द्रष्टुमभ्यागतोरणम् उपगम्याब्रवीद्रामा मगस्त्यो भगवान् ऋषिः। अगस्त्य उवाच। राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वा नरिन्वत्सा समरे विजयिष्यसि। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यमक्षयं परमं शुभम्। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमना मायुर्वर्धनमुत्तमम्। रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजायस्व विवस्वन्तं भास्करं भुवनेश्वरम्। सर्वदेवात्मको ह्येषा तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः। एषा ब्रह्मश्च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमसोमो ह्यपाम्पति। पितरो वसवस्याद्या ह्यस्विनौ मरुतो मनुः। वायुर्वह्नि प्रजा प्राणा ऋतुकर्ता प्रभाकरः। आदित्य सविता सूर्यः खगः पूषा गभस्तिमान्। सुवर्णसदृशो भानुः स्वर्णरेता दिवाकरः। हरिदश्वसहस्राक्षी सप्तसप्तिर्मरीचिमान्। तिमिरोन्मतवा शम्भु स्वष्टा मार्ताण्ड अंशुमान्। हिरण्यगर्भशिशिरस्तपनो भास्करो रविः। अग्निगर्भोदिते पुत्र शङ्खशिशिरनाशनः। व्योमनाथस्तमो भेदी ऋग्याजुत्सामपारगः। गणवृष्टिरपां मित्रो विन्ध्यावीतिप्लवं गमः। आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः। रविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः। नक्षत्रग्रहताराणामधिपो विश्वभावनः। तेजसामपि तेजस्वी द्वादशात्मान् नमोऽस्तु ते। नमः पूर्वाय गिरये पश्चिमामाध्रये नमः। ज्योतिर्गणानं पतये दिनाधिपतये नमः। जयाय जयभद्राय हर्यस्वाय नमो नमः। नमो नमः सहस्रांशो आदित्याय नमो नमः। नमः उग्राय वीराय सारङ्गाय नमो नमः। नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः। ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे। भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने। कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः। तप्तचामीकराभाय वह्नये विश्वकर्मणे। नमस्तमोऽभिनिघ्नाय रवये लोकसाक्षिणे। नाशयात्येष वै भूतं तथैव सृजति प्रभुः। पायत्येष तपत्येष वर्षत्येष गभस्तिभिः। एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः। एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणाम्। वेदाश्च क्रतवश्चैव क्रतूनां फलमेव च। यानि कृत्यानि लोकेषु सर्वण्येषु रविः प्रभुः। येन मापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च। कीर्तयन् पुरुषः कश्चिन्नावसीदति राघवः। पूजायश्चैवमेकाग्रो देवदेवं जगत्पतिम्। एतत्त्रिगुणितं जाप्त्या युद्धेषु विजयिष्यसि। अस्मिन् क्षणे महाबाहो रावणं त्वं वदिष्यसि। एवमुक्त्या तदागस्त्यो जगाम च यदागतम्। एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा। धारयामास सुप्रीतो राघवः प्रयतात्मवान्। आदित्यं प्रेक्ष्य जप्त्या तु परं हर्षामवाप्रुवान्। त्रिराचम्य शुचिर्भूत्वा धनुराधाय वीर्यवान्। रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत्। सर्वयत्नेन महता वधेतस्य द्रुतोऽभवत्। अत रविवरद निर्लिक्ष्य रामं मुदितमानः परमं प्रहृष्यमाणः। निशिचरपति संक्षयं विदित्वा सुरगणमध्यगतो वचस्वरेति। इति श्री आदित्यहृदयं सम्पूर्णम्।